गणपतिगुं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम्। ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ भद्रं कर्णेभिः शृणुयाम देवाः। भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैर्यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। अधातः पञ्चाङ्गरुद्राणान्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः। हरिः ॐ। ओङ्कारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर। नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः। ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। यात यशस्शिवतमा शिवं बभूवते धनुः। शिवाचरव्या यातपतया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय। ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः। ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः। ॐ शिं अपैतु मृत्युरमृतन्न आगन्वैवस्वतो नो अभयं कृणोतु। पर्णं वनस्पतेरिवाभिनस्सीयतागुं रयः सशतान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय। शिं पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः। ॐ वां प्राणानां ग्रन्थिरचिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय। वां उत्तराङ्गरुद्राय नमः। यत्र कुत्र स्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजयेन्नित्यं यकाराय नमो नमः। ॐ भूर्भुवस्सुवः। ॐ यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय। ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पद्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सूरिणः। ॐ नमो भगवते रुद्राय। ॐ पूर्वमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ मं अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रपराञ्जनद्युतिनिवं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदंशाङ्कुरं सप्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्चेखरं वन्दे दक्षिणमेश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम्। ॐ नमो भगवते रुद्राय। ॐ दक्षिणमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः। प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माव्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्घनैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम्। ॐ नमो भगवते रुद्राय। ॐ पश्चिममुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणरसः संसक्तकरुणोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम्। ॐ नमो भगवते रुद्राय। वां ॐ उत्तरमुखाय नमः। ॐ भूर्भुवस्सुवः। ॐ यम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। व्यक्ताव्यक्तगुणेतरं परतरं षट्त्रिंशतत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः। ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं कव्यापि तेजोमयम्। ॐ नमो भगवते रुद्राय। ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वह्याग्नेय्यां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेत् न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवा सन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषाघुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः। सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषाघुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः। अगुंसस्सुषद्वसुरन्तरिक्षसद्धोता वेदिशदतिर्धुरो न सतु नुसद्वरसदुतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः। त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः। नमः श्रुत्याय च पथ्याय च नमः काट्याय च नेप्याय च
नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षशतेषुधे निषेर्य शल्यानां मुखाशिवो नः सुमना भव मुखाय नमः नीलग्रीवास्सितिकण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवास्सितिकण्ठादिवगुं रुद्रा उपश्रिताः तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्यां नमः या ते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडया मणिबन्धाभ्यां नमः ये तीर्धानि प्रसरन्ति श्रुकावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यां नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो भक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रदकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विज्यं धनुः कपर्धिनो विशल्यो बाणवागुम् उत अनीसन्नस्येषव आभुरस्य निसङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमा नाभ्यै नमः मीडुष्टमशिवतमसि वो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि कट्यै नमः ये भूतानामधिपतयो विसिकासः कपर्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विद्यन्ति पात्रेषु पिबतो जनानो तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सचिराजातवेदा अक्षरं परमं पदं वेदानागुं शिर उत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सु वरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानभुक्षन्तमुतमानभुक्षितं मानो वधे पितरं मोतमातरं प्रियामाणस्तनुवो रुद्ररीरिषः ऊर्भ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो तीह्यवतधन्वा पिनाकहस्तकृत्तिवासा जानुभ्यां नमः
सगुं सृष्टसि सोमपा बाहुषद्यूर्ध्वधन्वा प्रतिहिताभिरस्ताः बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः जङ्गाभ्या नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु वल्पाभ्या नमः ये पदां पतिरक्षय ऐलवृदा युयुतः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्या नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय शुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वौषटो प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्यां याश्च ते हस्तैषवपराता भगवो वपा अस्त्राय पटु ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसि इति दिग्बन्धः। ॐ नमो भगवते रुद्रायेति नमस्कारान्यसेतु। ॐ मूर्ध्यै नमः नं नासिकायै नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्रां नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊर्भ्यां नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो मूर्ध्यै नमः अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः हंसाम् अङ्गुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसों मध्यमाभ्यां नमः हंसैं कनिष्ठिकाभ्यां नमः हंसौं हंसाम् अङ्गुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसो मध्यमाभ्यां नमः हंसैं अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं सरसे स्वाहा हंसों शिखायै वषटु हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटु हंसः अस्त्राय पटु ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः गमागमस्तं गमनादिशून्यं सिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेतज्ञर्माल्यं सोऽहं भावेन पूजयेत् हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् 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 हंसेति यो ब्रूयाद्धंसो नाम सदाशिवः एवन्यासविधिं कृत्वा ततः सम्पुटमारभेत्।
ఓం భూర్భువస్సువః ఓం ఓం త్రాతారమింద్రమవితారమింద్రగుం హవే హవే సుహవగుం సూరమింద్రం ఉవేనుచక్రం పురోహూతమింద్రగ్స్వస్తి నో మఘవాదాత్వింద్రః. ఓం నమో భగవతే రుద్రాయ. ఓం ఓం పూర్వదిగ్భాగే ఇంద్రాయ నమః. ఓం భూర్భువస్సువః ఓం నం త్వన్నో అగ్నే వరుణస్య విద్వాన్ దేవస్య హేఢో వయాసి శ్రేష్ఠః. యజిష్టో వహ్నితమస్సోషానో విశ్వాద్వేషాగుంసి ప్రముగ్ధ్యస్మతు. ఓం నమో భగవతే రుద్రాయ. నం ఓం ఆగ్నేయదిగ్భాగే అగ్నయే నమః. ఓం భూర్భువస్సువః ఓం ఓం సుగంధః పంథామభయం కృణోతు. యస్మిన్నక్షత్రే యమయేతి రాజా యస్మిన్నేనమభ్యసించంత దేవాః తదస్య చిత్రగం హవిషా యజామా. ఓం నమో భగవతే రుద్రాయ. ఓం ఓం దక్షిణదిగ్భాగే యమాయ నమః. ఓం భూర్భువస్సువః ఓం భం అసున్వంతమయజమానమిచ్చస్తేన స్యేత్యాంతస్కరస్యాన్వేషీ అన్యమస్మదిచ్చ సాతయిత్యా నమో దేవి నిరుతే తుభ్యమస్తు. ఓం నమో భగవతే రుద్రాయ. భం ఓం నిరుతదిగ్భాగే నిరుతయే నమః. ఓం భూర్భువస్సువః ఓం గం తత్వాయామి బ్రహ్మణా బంధమానస్తదా సాస్తే యజమానో హవిద్భిః అహేడమానో వరుణేహ బోద్ధురుసగుం సమాన ఆయు ప్రమోషీః. ఓం నమో భగవతే రుద్రాయ. గం ఓం పశ్చిమదిగ్భాగే వరుణాయ నమః. ఓం భూర్భువస్సువః ఓం వం ఆనో నియుధ్యస్యతనీభిరధ్వరం సహస్రణీభిరుపయాహి యజ్ఞం వాయో అస్మిన్ హవిషి మాదయస్వ యూయం పాత స్వస్తి విస్సదానః. ఓం నమో భగవతే రుద్రాయ. వం ఓం వాయవదిగ్భాగే వాయవే నమః. ఓం భూర్భువస్సువః ఓం తే వయగుం సోమవ్రతే తవ మనస్తనోషు బిభ్రతః ప్రజావంతో అసీమహి ఇంద్రాణి దేవీ సుభగా సుపత్నీ. ఓం నమో భగవతే రుద్రాయ. తేం ఓం ఉత్తరదిగ్భాగే కుబేరాయ నమః. ఓం భూర్భువస్సువః ఓం రుం తమీశ ఆనంజగతస్తస్తు షష్పతిం ధియం జన్మవవసే హోమయే వయం పూషాణో యదా వేద సామసద్రుధే రక్షితా పౌరదబ్దస్వస్తయే. ఓం నమో భగవతే రుద్రాయ. రుం ఓం ఈశాన్యదిగ్భాగే ఈశానాయ నమః. ఓం భూర్భువస్సువః ఓం ద్రాం అస్మే రుద్రామేహనా పర్వతాసో ఉత్రహత్యే బరహూతౌ సజోషాః యస్యంసతే స్తువతే ధాయి వజ్ర ఇంద్రజ్యేష్ఠా అస్మాం అవంతు దేవాః. ఓం నమో భగవతే రుద్రాయ. ద్రాం ఓం ఊర్ధ్వదిగ్భాగే ఆకాశాయ నమః. ఓం భూర్భువస్సువః ఓం యం స్యోనా పృథివీ భవాన్ వృక్షరా నివేశనీ యచ్చానः శర్మ సప్రదాః. ఓం నమో భగవతే రుద్రాయ. యం ఓం అధోదిగ్భాగే పృథివ్యై నమః. ఓం భూర్భువస్సువః ఓం ఓం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. త్రాతారమింద్రమవితారమింద్రగం హవే హవే సుహవగుం సూరమింద్రం ఉవేణుచక్రం పురోహూతమింద్రగ్స్వస్తి నో మఘవాదాత్వింద్రః. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఓం నమో భగవతే రుద్రాయ. ఓం ఓం పూర్వదిగ్భాగే లలాటస్థానే ఇంద్రాయ నమః. ఓం భూర్భువస్సువః ఓం నం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. త్వన్నో అగ్నే వరుణస్య విద్వాన్ దేవస్య హేఢో వయాసి శ్రేష్ఠాః యజిష్టో వహ్నితమస్సోషానో విశ్వాద్వేషాగుంసి ప్రముగ్ధ్యస్మతు. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ.
ఓం నమో భగవతే రుద్రాయ. నమ ఓం ఆగ్నేయదిగ్భాగే నేత్రస్థానే అగ్నయే నమః. ఓం భూర్భువస్సువః. ఓం ఓం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. సుగంధః పంతామభయం కృణోతు యస్మిన్నక్షత్రే యమయేతి రాజా యస్మిన్నేనమభ్యసించంత దేవాః తదస్య చిత్రగుం హవిషాయ జామా. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఓం నమో భగవతే రుద్రాయ. ఓం దక్షిణదిగ్భాగే కర్ణస్థానే యమాయ నమః. ఓం భూర్భువస్సువః. ఓం భం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. అసున్వంతమయజమానమిచ్చస్తేన స్యేత్యాంతస్కరస్యాన్వేషీ అన్యమస్మదిచ్చ సాతయిత్యా నమో దేవి నిరుతే తుభ్యమస్తు. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఓం నమో భగవతే రుద్రాయ. వం ఓం నిరుదిగ్భాగే ముఖస్థానే నిరుతయే నమః. ఓం భూర్భువస్సువః. ఓం గం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. తత్వాయామి బ్రహ్మణా వందమానస్తదా స ఆస్తే యజమానో హవిర్భిః అహేడమానో వరుణేహ భోదృశగుం సమాన ఆయుఃప్రమోషీః. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఓం నమో భగవతే రుద్రాయ. గం ఓం పశ్చిమదిగ్భాగే బాహుస్థానే వరుణాయ నమః. ఓం భూర్భువస్సువః. ఓం వం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఆనో నియద్భ్యస్తనేభిరధ్వరం సహస్రనేభిరుపయాహి యజ్ఞం. వాయో అస్మిన్ హవిషి మాదయస్వ యూయం పాదస్వస్తిభిः సదా నః. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఓం నమో భగవతే రుద్రాయ. వం ఓం వాయవ్యదిగ్భాగే నాసికాస్థానే వాయవే నమః. ఓం భూర్భువస్సువః. ఓం తే నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. వయగుం సోమౌ వ్రతే తవ మనస్తనోషు బిభ్రతః ప్రజావంతో అసీమహి ఇంద్రాణి దేవీ సుభగా సుపత్నీ. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఓం నమో భగవతే రుద్రాయ. తేం ఓం ఉత్తరదిగ్భాగే జఠరస్థానే కుబేరాయ నమః. ఓం భూర్భువస్సువః. ఓం రుం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. తమేశ ఆనంజగతస్తస్తు షష్పతిం ధియం జన్మమవసే హోమయే వయం పూషాణో యదా వేద సామసద్రుధే రక్షితా పాయురబ్ధస్వస్తయే. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఓం నమో భగవతే రుద్రాయ. రుం ఓం ఈశాన్యదిగ్భాగే నాభిస్థానే ఈశానాయ నమః. ఓం భూర్భువస్సువః. ఓం ద్రాం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. అస్మే రుద్రామేహనా పర్వతాసో ఉత్రహత్యే బరహూతౌ శజోషాః. యస్యంసతే స్తువతే ధాయి వజ్ర ఇంద్రజ్యేష్ఠ అస్మాన్ అవంతు దేవాః. నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. ఓం నమో భగవతే రుద్రాయ. ద్రాం ఓం ఊర్ధ్వదిగ్భాగే మూర్ధస్థానే ఆకాశాయ నమః. ఓం భూర్భువస్సువః. ఓం యం నమః శంభవే చ మయో భవే చ నమః శంకరాయ చ మయస్కరాయ చ నమః శివాయ చ శివతరాయ చ. యోనా పృథివీ భవాన్ వృక్షరా నివేశనీ యచ్చానః శర్మ సప్రదాః.
नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय। यम् ॐ अधो दिग्भागे पादस्थाने पृथिव्यै नमः। ॐ भूर्भुवस्सुवः। ॐ विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ शिखास्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ शिरसि स्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ स्वात्रोषि प्रचेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ मूर्ध्निस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ ललाटस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ उशिगसि कवि रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ नेत्रस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अङ्गारिरसि बम्बारि रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ कर्णस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ आवस्युरसितवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ मुखस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ चन्द्यूरसि मार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ कण्ठस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ सम्राडसि कृशानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ बाहुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ हृदयस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ प्रतक्वासि नमस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ नाभिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ असंवृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ कटिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ मृतधामासि सुवज्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ ऊरुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ब्रह्मज्योतिरसि सुवर्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ जानुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अजो ओस्येकपात् रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ जङ्गास्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहि गुंसीः। ॐ नमो भगवते रुद्राय। ॐ पादस्थाने रुद्राय नमः। त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसत्पस्वापदं
शत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु मनो ज्योतिर्जुषतामाज्यं विच्छिन्नैर्यज्ञगुं समिमं ददातु या इष्टा वशसो निमृचश्चताः सन्ददामि हविषा कृतेन गुह्याय नमः अभो ओद्यग्निः समिदा जनानां प्रतिदेनमिवायतीमुषासं यः वा इव प्रभयामुज्जिहाना प्रभानवस्य स्रतेनाकमच्च नाभ्यै नमः अग्निर्मूर्धा दिवक्ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सिजिन्वती हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्तां पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैदितोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्टिं दददभ्याववृस्वा शिरसे नमः ब्रह्मा आत्मन् वदसृजतां तदकामयतां समात्मना पद्येति आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै दशमगुं हूतप्रत्यशृणोतु स दशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयतां तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतं त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नु हैनागश्चतुर्हूतार इत्याचक्षते तस्मा शुश्रूषपुत्रानागुं हृद्यतमः नेदिष्ठो हृद्यतमः नेदिष्ठो ब्रह्मणो भवति य एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहोता तन्मे मनस्शिव संकल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संमितमनुसयन्ति प्राणस्तन्मे मनस्शिव संकल्पमस्तु येन कर्माण्यपशो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्शिव संकल्पमस्तु यत्प्रज्ञानमुतचेतो द्विजश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नरुते किञ्चन कर्म क्रियते तन्मे मनस्शिव संकल्पमस्तु सुषारदिरस्वानि वयन्मनुष्या आन्ने नीयतेभिः सुविर्वाजिन इव
उत्प्रतिष्ठन् यदजिरञ्चिविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् वृषस्सामयजोगुंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्श्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनावमाय्यं न च पञ्चत्रिगुंशतैर्यत्परं च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यौ पृथिवी चान्तरिक्षं च ये पर्वताः प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकाशदशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निचित्तेष्ठकास्तगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्त्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा उणुतुमिन्दुं स्थावरं जङ्गमं यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो देशस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्युस्सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतप्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतप्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकैर्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्तियमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्भिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवत विश्वतः पातु सम्बाहुभ्यान्नमतिसम्पतत्रयद्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदा नदीयेत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभावितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररेशस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडिष्टमाय तव्यसे ओचे मचन्तमगुं हृदे
सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनस्शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवह सबुद्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवस्तन्मे मनस्शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनस्शिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते पशुसै यस्य देवाः यस्य छायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनस्शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनस्शिवसङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्ठाङ्करीषिणीम् ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनस्शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवञ्च तत्तुल्यं तन्मे मनस्शिवसङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनस्शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातुं स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतै यच्च भव्यम् उतामृतत्वशेषाणः यदन्नेनातिरोहति एतावानस्य महिमाम् अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयेत्पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं यक्रामतो शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्मयुग्मस्य रद्धविः सप्तास्यासन् पदिदयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अपद्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषराज्यं पशुगुस्तागुश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः वृषः सामानि जिज्ञिरे छन्दागुं च जिज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्ताम् एके चोभयादतः गावो हयज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं व्यददुः कथिताभ्यकल्पयन् मुखं किमस्य कौ बाहु कावूरूपाधावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैस्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रदिशस्ततस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा
अद्भ्यः सम्भूतपृथिव्यैर्साच्च विश्वकर्मणः समवर्तताधि तस्य त्वस्था विदधद्रूपमेति तत्पुरुषस्य विश्वमायाणमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्चते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुंसिखायै वषटु आशुस्यशानो वृषभो न युग्मो घनाघनः क्षोभनर्षर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुंसेना अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण दुष्णुना युत्कारेण दुश्चवनेन दुष्णुना तदिन्द्रेण जयत तस्य हद्वै युधो नरहिषुहस्तेन वृष्णा सैषुहस्तैः सनिसङ्गिभिर्वसे सृग्स्रष्टा सयुध इन्द्रो गणेन सगुं स्वष्टस्य सोमपा बाहुषद्योर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीया रदेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन्सेना प्रमृणो युधा जयन्नस्माकमेध्यवितारधानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसां युमगुं स जाता अनुवीरयद्वमिन्द्रगुं सकायोऽनुसगुं रबध्वं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमानवग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्रदमातिष्ठगोवितु अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चपनपृतनाषाढयुध्योऽस्माकगुंसेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणायज्ञपुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानां मरुतागुं सद्धवुग्रं महामनसां भुवनच्चवानां घोषो देवानां जयतामुदस्तातु अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरावत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधानि सत्त्वनां मामकानां महागुंसीम् उद्वृत्रहन् वाजिनानुद्रधानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो नः शर्म इन्द्रो नस्तत्र वृत्रः विश्वः शर्म यच्छतु असुरा न जयन्तत प्रतिरदस्या प्रतिरदत्तं यदप्रतिरदं द्वितीयो होतान्वाः प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यदो अनभिजितमेवाभिजयतिं दशच्चं भवति दश अक्षरा विराट् विराज्येमौ लोको विधृता वनयोर्लोकयो विधृत्या अदो दश अक्षरा विराडन्नं विराट् विराज्येमान्नाद्ये प्रतितिष्ठत्यस दिववाम् अन्तरिक्षमन्तरिक्षमिवाग्निध्रमाग्निध्रे ॐ नमो भगवते रुद्राय आशुस्यशानो अप्रतिरथं कवचाय
प्रतिपूरुषमेककपालान् निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्मासि शर्म यजमानस्य शर्म मे यच्चैक एव रुद्रो न द्वितीयायतस्थाकुस्ते रुद्रपशुस्तञ्जुषस्त्वेषते रुद्रभागः सहस्वस्राम्बिकया तञ्जुषस्वभेषजङ्गवेश्वाय पुरुषाय भेषजमदो अस्मभ्यं भेषजगुं सुभेषजै यथा सती सुखं मेषाय मेष्या अव आम्बरुद्रमदिमह्यवदेवं त्रयम्बकं यदा न श्रेयसकरद्यदानो वश्यसकरद्यदानः पशुमतकरद्यदानो व्यवसाययातु त्रयम्बकैर्यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवततधन्वा पिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपालान् निर्वपति जाता एव प्रजा रुद्रान् निर्वदयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान् निर्वदयते एककपाला भवन्ति एकधैव रुद्रं निर्वदयते नाभिगारयति यदभिगारयेतु अन्तरवचारुणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्दिरुद्रस्य बाघदेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिको स्वायामेव दिशि रुद्रं निर्वदयते रुद्रो वा अपसुकाया आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेध्वन्ति स्यात् यमेव द्वेष्ठीं तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यानुं चतुष्पदे जुहूति एष वा अग्नीनां षड्बीषो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वदयते एष ते रुद्रभागः सहस्वस्याम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्तीं युगुं हिनस्तीं तयैवैनगुं सहशमयतीं भेषजङ्गव इत्याह यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अव आम्बरुद्रमतिमहीत्याह आशिषमेवैतामासास्ते त्र्यम्बकैर्यजामह इत्याह मृत्योर्मुक्षीयमामृतादिति भावैतदाह उत्किरन्ति भगस्य लेप्सन्ते मूते कृत्वा सजन्ति यदा जनय्यते वशङ्करोति तादृगेव ततो एष ते रुद्रभाग इत्याह निरवत्यै अप्रतेक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते येस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यञ्चरुं पुनरेत्य निर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति ओ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् त्वमग्ने रुद्रो असुरो महो दिवस्त्वं सिद्धो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्याशङ्गयस्त्वं पूषा विदतः पाशिनुत्मनाम् आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरण्यरूपमवसे कृणुध्वम् अग्निर्होता निशसादाय जीयानुपस्ते मातुः सुरबाहुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमध्ययुद्धः साध्वीमकद्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्यां स आयुराघा सुरभिर्वसानो भद्रामकद्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिहद्वीरुदः समञ्जन्नं सद्यो जज्ञानो विहीमिद्यो अख्यता रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनीकहोतर्दोषं
त्वे वसूनि पूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि दद्रे पावके तुभ्यन्ता अङ्गिरस्तमविश्वा सुक्षितय पृथक् अग्ने कामाय ये मिरे अस्यामतङ्कमग्ने तवोत्यस्यामरयुगं रयुवः सुवीरम् अस्यामवाजमभिवाजयन्त्योऽस्यामद्युम्नमजराजरन्ते श्रेष्ठैयविष्टभारताग्नेऽद्युमन्त माभरां वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नाणदद्यर्यविष्टः यः पावकपुरुतमपुरोनिवृदोन्यग्निरनुयाति वर्वन्नो आयुष्टे विश्वतो दददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षिताधिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्ठितिं देवस्प्रतिप्रथमं यज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सु भ्रमणा अजस्रमिन्दानयेनञ्जरते स्वादीक् शुचिपावकवन्द्योऽग्ने बृहद्भिरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवृर्या वद्यौ दुर्दर्शमायुश्रिये रुचाणः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरयनयः सुरेताः आयदिशे नृपतिन्तेज आनुःसुचिरेतो निषक्त्यन्ध्यौरभीके अग्निः श्रद्धमणवध्यै युवानग्स्वादयन् जनयः सोदयच्च स तेजीयसा मनसा त्वोतवुत शिक्षस्वपत्यस्य शिक्षोः अग्नेरायो ऋतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहगुं प्रयुगुं सहस्व आभरां त्वगिं हि सत्यो अद्भुतो दाता वायस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय वेदसे सोमैर्विधेयमाग्नये वद्माहि सोनो अस्यद्मसद्वा चक्रे अग्निर्जनुषाज्मान्नम् सत्वन्नवोर्जसनवोर्जन्धाराजेवजेरवृखे क्षेष्यन्तः अग्न आयोगुंसि पवस आशुवोर्जमि सञ्चनः आरे बाधस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयि अग्ने पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षियक्षिषां सनपावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिर्गुष्यच्छयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्धो मारुतं वृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विगतपासिनुत्मनां देवा देवेषु श्रयद्भं प्रथमा द्वितीयेषु श्रयद्भं द्वितीयास्तृतीयेषु श्रयद्भं तृतीयाश्चतुर्देषु श्रयद्भं चतुर्दा पञ्चमेषु श्रयद्भं पञ्चमा षष्ठेषु श्रयद्भं षष्ठा सप्तमेषु श्रयद्भं सप्तमा अष्टमेषु श्रयद्भं अष्टमा नवमेषु श्रयद्भं नवमा दशमेषु श्रयद्भं दशमा एकादशेषु श्रयद्भं एकादशा द्वादशेषु श्रयद्भं द्वादशा त्रयोदशेषु श्रयद्भं त्रयोदशा चतुर्दशेषु श्रयद्भं चतुर्दशा पञ्चदशेषु श्रयद्भं पञ्चदशा षोडशेषु श्रयद्भं षोडशा सप्तदशेषु श्रयद्भं सप्तदशा अष्टादशेषु श्रयद्भं अष्टादशा एकान्नविगुंसेषु श्रयद्भं
एकान्न विगुंसा विगुंसेयसस्रेद्धं विगुंसा एकविगुंसेयसस्रेद्धम् एकविगुंसा द्वाविगुंसेयसस्रेद्धं द्वाविगुंसास्त्रयो विगुंसेयसस्रेद्धं त्रयो विगुंसा चतुर्विगुंसेयसस्रेद्धं चतुर्विगुंसा पञ्चविगुंसेयसस्रेद्धं पञ्चविगुंसा षड्विगुंसेयसस्रेद्धं षड्विगुंसा सप्तविगुंसेयसस्रेद्धं सप्तविगुंसा अष्टाविगुंसेयसस्रेद्धं अष्टाविगुंसा एकान्नत्रिगुंसेयसस्रेद्धं एकान्नत्रिगुंसास्त्रिगुंसेयसस्रेद्धं त्रिगुंसा एकत्रिगुंसेयसस्रेद्धं एकत्रिगुंसा द्वात्रिगुंसेयसस्रेद्धं द्वात्रिगुंसास्त्रयस्त्रिगुंसेयसस्रेद्धं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाहम् उत्तरे भवताम् उत्तरवर्त्मानवत्तरसत्त्वानः यत्कामैदं जुहूमि तन्मे संवृध्यताम् वयज्ञस्यामपतयोरयीनाम् ॐ भूर्भुवस्वः स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटु ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः ॐ हगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिधुर्धुरो नसतु नुसद्वरसदुतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु प्रतद्विष्णुस्तवते वीर्याय मृगो न भीमः कुचरो गिरिष्टाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वाम् त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनामृत्योर्मुक्षीयमामृतातु तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टा रूपाणि विगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं दधातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमां वरसा नमः ॐ यः प्राणतो निमिषतो महित्वैकयिद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमां शिरसा नमः ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुषो वेन आवहां सबुध्निया उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवहां दृष्ट्या नमः ॐ महिर्ध्यौ पृथिवी च न यमै यज्ञं मिमिक्षतां विपृतान्नो भरीमभिः मनसा नमः ॐ उपश्वासय पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतु सदुन्दुभे सजूरिन्द्रेण देवैर्दोराद्दवीयो अपसेदशत्रूणो वचसा नमः ॐ अग्नेनय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्युस्मज्जुहुराणमेनो भूयिष्ठान्ते नमभुक्तिं विधेमां पद्भ्या नमः ॐ याते अग्ने रुद्रयातनोस्तयानः पाहि तस्यास्ते स्वाहा याते अग्ने यासया रजासया हरासया तनुर्वरिशिष्ठा गह्वरेष्ठोग्रं वचो अपावदीं तेषं वचो अपावदीगुं स्वाहा कराभ्या नमः ॐ यमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा कविशस्तावहन्त्वेनाराजन् हविषा मादयस्व करणाभ्या नमः वरसा सरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां करणाभ्यां प्रणामोऽष्टाङ्गमुच्यते।